विश्वविद्यालयानुदान आयोग द्वारा प्रायोजितायां संस्कृत ईपीजी पाठशालायाम् अत्र भवतां समेषां स्वागतं व्याहरामि। हरिराम मिश्रोऽहं जवाहरलाल नेहरू विश्वविद्यालयस्य विशिष्टे संस्कृताध्ययन केन्द्रे पाठयन् अस्मि। तत्र च मया शिक्षाविषयं, व्याकरणविषयं, प्रातिशाख्यम्, अन्याश्च विषयान् आश्रित्य प्रायशः परःशतं छात्राः पाठिताः। तेषु इदानीं केचित् केन्द्रीयविश्वविद्यालयेषु, केचिच्च महाविद्यालयेषु पाठयन्तः एतानेव विषयान् आश्रित्य अनुसन्धानपरायणाश्च बहवश्छात्राः सन्ति। अद्य अस्मिन् पाठ्यक्रमे पाणिनीयशिक्षाविषयमाश्रित्य तत्र वर्णानाम् उत्पत्तिक्रमः, वर्णानां स्थान प्रयत्नविवेकः इत्यादि विषयमाश्रित्य अद्य इयं पाठशाला भविष्यति, अयं पाठस्य उपक्रमः भविष्यति। तत्र इदमवधेयं भविष्यति यत् वर्णानाम् उच्चारणक्रमे कथं वर्णानाम् उच्चारणं भवति, यथा तत्रोच्यते पाणिनीयशिक्षायाम् आत्मा बुद्ध्या समेत्यार्थान् मनोयुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतं सोदीर्णो मूर्ध्न्यवियतो वक्त्रमापद्य मारुतः वर्णाञ्जनयते इत्यादि। इत्येवं रूपेण वर्णानाम् उत्पत्तौ का प्रक्रिया स्वीक्रियते, अथ च वर्णानाम् उच्चारणकाले तेषां प्रयत्नः कः भवति, तेषाम् उच्चारणकाले स्थानस्य कः विमर्शः अस्ति, यथा कश्चित् वर्णः कण्ठस्थानिकः, कश्चित् तालव्यस्थानिकः इत्येवं सर्वेषामेव वर्णानाम् उच्चारणस्थानम्, उच्चारणस्य प्रयत्नः कः इत्यादि अस्य विमर्शस्य विषयः भविष्यति। अथ च वर्णानां संख्या कियती भविष्यति, यथा वर्णाः त्रिषष्टिः चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः, तर्हि एवम् अस्मिन् पाठ्ये एतेषां विषयाणां भवद्भिः अधिगमः करिष्यते। स्वरज्ञानाधीनमेव अर्थनिर्धारणमपि प्रसिद्धमेव। स्वरभेदादर्थभेदस्तु मन्त्रोहीनः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो नतमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुः स्वरतोपराधात् इत्यादिना बहुप्रमाणितो भवत्येव। इत्थमेव वक्तुं पार्यते यत् स्वरादिज्ञानसम्पादनमुखेन वेदार्थनिर्धारणे शिक्षाशास्त्रस्य वर्तते महती काचित् सार्वजनीनातिरोहिता भूमिका। अत्रेदमपि प्रकारान्तरेणाभिधातुं शक्यते यत् वेदमन्त्राणां स्वरज्ञानादि पूर्वक यथार्थरूपेण उच्चारणस्य या पद्धतिः अस्माकं चिरन्तनाचार्यैः समाविष्कृता तदेव शिक्षाख्यं विद्याप्रस्थानम्। अस्मिन् विद्याप्रस्थाने कति वर्णाः, कति स्वराः, कथं तेषां प्रयोगः, कति वर्णानाम् उच्चारणस्थानानि, कस्तावत् प्रयत्नः, तस्य कति भेदाः, वर्णानाम् उच्चारणविधिः, पाठकभेदः, पाठकस्य गुणः, पाठदोषः, उत्तमपाठस्य फलमित्यादि विषयाः शिक्षाग्रन्थेषु अहमहमिकया विन्यस्ताः वर्तन्ते। तेषु विषयेषु मुख्यत्वेन पाठकविषय आनुषङ्गिकत्वेन तत्सम्बन्धिनोऽन्येऽपि विषया इह विचार्यन्ते। अत्रेदमभ्युपगन्तव्यं यत् शिक्षाशास्त्रस्य सर्वासु प्रतिपाद्यसामग्रीषु पाठकविषयप्रतिपादनमतीव महत्वास्पदं सर्वातिशायि च स्थानं बिभर्ति। सर्वासामपि वर्णोच्चारणादिकारणसामग्रीणां तत्रैव विद्यमानत्वात् तद्यथा सर्वाण्यपि उच्चारणस्थानानि तत्रैव विद्यमानानि भवन्ति। आभ्यन्तरप्रभृतिप्रयत्नोऽपि तैरेव विधेयो भवति। किंच वर्णोच्चारणविषयकः सर्वोऽपि व्यापारः पाठकैरेव सम्पादनीयः। साधु पाठजनितफलमपि च साधु पाठजनितपापमपि पाठके नैव लभ्यते। तस्मात् पाठकविषयः प्रायः सर्वासु शिक्षासु वर्णितोऽस्ति। सम्प्रति पाणिनीयशिक्षानुसारं पाठकः इति विषयः विचार्यते। पाठकभेदः तल्लक्षणं च इदानीं विचार्यते। पाणिनीयशिक्षानुसारं पाठकस्य द्विविधः भेदः कृतोऽस्ति, उत्तमोऽधमश्च। तत्राधमपाठकस्य षड्विधत्वं प्रतिपाद्यते। तथा च श्लोकः
गीति शीघ्री शिरः कंपी तथा लिखित पाठकः अनर्थज्ञोल्पकंठश्च षडेते पाठकाधमाः। पाठक विषय कोऽयं श्लोकः शिक्षा पंजिकादिषु नोपलभ्यते, तथापि सायण प्रणीतायां ऋग्वेद भाष्य भूमिकायामपि च याज्ञवल्क्य शिक्षा शैशिरीय शिक्षादिषु ग्रंथेषु उपलभ्यते एव। तस्मात् तदर्थः विश्लेषणीयः। अस्यायमर्थः यत् गीति शीघ्री शिराकंपी लिखित पाठकः अनर्थज्ञः अल्पकंठश्च इत्येते षट् पाठकेषु अधमाः। तत्र गीति यस्तावत् पाठकः गायन्निव मंत्रवर्णादीनाम् उच्चारणं विदधाति स गीतीत्युच्यते। मंत्रादीनां पाठप्रसंगे क्वचित् निर्धारित मात्रा कालमतिक्रम्य क्वचिच्च तत्संक्षिप्य च मंत्राणाम् उच्चारयिता गीतीत्याख्यो अधम पाठको भवति। शीघ्री अतीव द्रुततया वेदमंत्रादीनां पाठकः शीघ्रीत्याख्योऽधम पाठको भवति। यद्यपि वेदादिमंत्राणाम् अभ्यासवेलायां शीघ्रपाठः शास्त्रसम्मत एव, तथापि तदतिरिक्त कालेपि यः क्षिप्रमुच्चारयति स शीघ्री नामकोऽधमः पाठकः कथ्यते। शिराकंपी यः शिरः कंपयित्वा वेदामन्त्रादिपाठं पठति स शिरः कंपीत्युच्यते। उदात्तादिस्वराणां सूचनाय अंगुलिहस्त संचालनं शिक्षा शास्त्रानुगुणं वर्तते, न तावत् शिरः कंपनं केनापि शिक्षाशास्त्रेण सम्मतं वर्तते। तस्माद् मंत्रोच्चारण समये यः पाठकः शिरः कंपनं व्यापारमाचरति स तावत् शिरः कंपीत्युच्यते। लिखित पाठकः यस्तावत् गुरुमुखाद् वेदानधीत्य वेद प्रतिकृतिं कृत्वा स्वयमेव पठति स लिखित नामकोऽधम पाठक इत्युदीर्यते। अथवा लिखित वेदादि शास्त्रमेव प्रमाणीकृत्य तत्पाठकोऽपि अधम पाठक इत्यभिधीयते। उभयतः पाठः दोषावह कथमिति चेत् वेदस्य लेखन टङ्कणादौ प्रमादिवशाद् उभयत्रापि स्वरादि विषयकः दोषावसरो वर्तते। वेद मंत्र पाठे यदि स्वरे दोषस्तर्हि अर्थादिकं सर्वमपि दुष्टं भवति, तत्सर्वमध्ये तर्हि पापमेव जनयति। तस्माद् वेदाध्ययनस्य कश्चन विशिष्टो विधिः शास्त्रेषु प्रथितो वर्तते। प्राचीन काले सौत्रविधिना सदाचार संपन्न गुरुमुखोच्चारणानुच्चारण रूपाध्ययन मुखेन स्ववेदशाखानाम् अध्ययनं दीप्त संस्कार संस्कृत ब्रह्मचारिभिः क्रियते स्म। अद्यत्वेपि प्रायः गुरुमुखाद् वेदाध्ययनस्य परिपाटी तु दृश्यत एव। एतत् सर्वमेव वेदं समाप्य स्नायात् इति पारस्करगृह्यसूत्रैः स्वाध्यायोद्धेतव्यः इति श्रुतेश्च प्रमाणितं भवति। किंच गुरुमुखोच्चारणानुच्चारणार्थे एव वेदस्य श्रुतिनामकरणं सार्थक्यमुपयाति। किंच अनुपश्चात् श्रूयते यः सोऽनुश्रवः वेद इत्यर्थः। अयं भावः गुरुः पूर्वं मन्त्रान् उच्चारयति, पश्चात् तच्छ्रुत्वा शिष्याः तमनुकुर्वन्ति इति। एतत् सर्वमपि विवरणं गुरोः सान्निध्ये उपविश्य कर्णपरम्परया वेदज्ञानस्य औचित्यं तात्पर्यं चावधारयति दृढयति च। एवं भूतां वेदाध्ययनस्य नवच्छिन्न परम्परामवलम्ब्य यो वेदाध्येता भवति स एव वेदपाठजन्य फलस्याधिकारी भवति। तदन्यथाकारी पाठकस्तु निंद्यते एव यथा लिखित पाठकः। एवं भूतः पाठकस्तु वेदस्य मिथ्याज्ञान संतृप्तः सन् वैदिक मंत्रान् अन्यथैव व्याख्यां कुर्वन् स्वार्थहानिं परार्थहानिं च साधयति। लिखित पाठकस्य निंदा तु संस्कृत वाङ्मयस्य अन्य ग्रंथेष्वप्यवाप्यते। यथोक्तं नारदीय शिक्षायां पुस्तक प्रत्ययाधीतं नाधीतं गुरुसन्निधौ न भ्राजते सभा मध्ये जारगर्भ इव स्त्रियाः। भविष्य पुराणेपि वेदान् विलिख्य पठनं सर्वथा निषिद्धं मतं तद्यथा वेदानां पुस्तकं यच्च लिखित्वा तन्न वाचयेत् तथा तत्रोदितान् मंत्रान् लिखित्वा तन्न वाचयेत्। श्रीमहाभारतेऽपि वेदज्ञानाय वेदलेखनं निन्दितं। तत्र प्रतिपादितं यत् यथा वेदज्ञान विक्रेता वेदनिन्दकः निन्दनीयः तथैव वेदलेखकोऽपि। तस्मात् गुरुमुखात् स्वरादिदोषहीनं
मंत्रपाठमाकर्ण्यैव वेदपाठो विधेयः तद्यथा वेदविक्रयणश्चैव वेदानां चैव दूषकाः वेदानां लेखकाश्चैव ते वै निरयगामिनः तत्र गुरुः अपि सामर्थ्यवान् स्यात् इत्यपि विचारितं याज्ञवल्क्यशिक्षायाम् अन्यथा यदि गुरुः समर्थः न भवति तदा शिष्यः तद्दोषान् अपि धारयति तस्मात् गुरुः नित्यं तथैव स्यात् यत्र सामर्थ्यम् अधिकं स्यात् उक्तमपि तत्र अविधानपरो नित्यं प्रायश्चित्तीयते नरः अनर्थज्ञः अर्थं जानाति इत्यर्थज्ञः न अर्थज्ञः इत्यनर्थज्ञः अर्थज्ञानरहितः इत्यर्थः पर्यवस्यति अनर्थज्ञ शब्दस्य अत्रायमभिप्रायः यो खलु वेदमन्त्रादीनाम् अर्थज्ञानहीनः सन् शब्दमात्रस्यैवोच्चारयिता स एव अनर्थज्ञाख्यो पाठको भवति एवं भूतयो पाठकः दशरामशरा इति साधुशब्दमपि कदाचित् दशरा मशरा इत्यसाधुतया उच्चारयन्ति अतएव यथा वह्निसंसर्गहीनं शुष्केन्धनमात्रं ज्वलनक्रियां सम्पादयितुं न प्रभवति तद्वदेव वेदार्थज्ञानहीनस्य जनस्य पाठस्य अकिञ्चित्करत्वान् नैष्फल्यमेवाभ्युपेयं भवति प्रतिपादितमेतद् भाष्यकृता व्याकरणमहाभाष्ये यदधीतमविज्ञातं निगदेनैव शब्द्यते अनग्नाविव शुष्कैदो न तज्ज्वलति करिचित् निरुक्तकारः भगवान् यास्कोऽपि स्थाणुरयं भारहारः किलाभूदधीत्य वेदान् न विजानाति योऽर्थं योऽर्थज्ञ इत् सकलं भद्रमश्नुते नाकमेति ज्ञानविधूत पाप्मा अर्थज्ञानशून्यस्य वेदाध्येतुः इत्यादिभिः अर्थज्ञानशून्यस्य वेदाध्येतुः भारहारत्वमेवाभिव्यनक्ति तस्मादर्थानुसन्धानपूर्वकं वेदादिशास्त्राध्ययनं पुण्यावहं मतम् अल्पकण्ठः अनभ्यस्तविद्यावशात् कदाचिदल्पशारीरिकशक्तिकारणात् प्रमादाच्च वर्णादीनाम् अनपेक्षितमन्दोच्चारणकर्ता अल्पकण्ठनामकोऽधमपाठको भवति अभ्यासात् तु पाठे गत्यादिकमायात्तेव तद्राहित्ये काठिन्यमनुभूयते अतएवोक्तम् अनभ्यासे विषम विद्या एवं प्रकारेण इह षड्विधाधमपाठकलक्षणं प्रतिपादितम् अधमपाठकस्य भेदं प्रतिपाद्य पाणिनिशिक्षाकारः सम्प्रति उत्तमपाठकस्य लक्षणम् अभिदधाति तथा च श्लोकः माधुर्यमक्षरव्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लयसमर्थं च षडेते पाठका गुणाः श्लोकेनानेन उत्तमपाठकस्य षड्विधवैशिष्ट्यं प्रतिपादितमस्ति इदानीं प्रत्येकलक्षणमादाय उत्तमपाठकस्य लक्षणं भेदाश्च विचार्यन्ते माधुर्यं मधुरस्य भावः माधुर्यमिति सुश्राव्यमित्यर्थः उत्तमपाठकस्य पाठः सदा कर्णप्रियो भवति पदच्छेदः स्पष्टोच्चारणाय अर्थज्ञानाय च पदानां विच्छिद्य सम्यग्रीत्या पाठः आवश्यको भवति तस्मात् शिक्षाशास्त्रानुसारं पदान्यर्थानुगुणं विभज्य तदीयोच्चारणम् उत्तमपाठकस्य अन्यतमं वैशिष्ट्यं भवति सुस्वरः शोभनः स्वरः सुस्वरः अर्थात् स्वरात्मकः पाठः उत्तमपाठकस्य अन्यद् वैशिष्ट्यं मन्तव्यम् धैर्यं धीरता मंत्राणां पाठे त्वरितेन न भ्राम्यं धैर्यं धीरता मंत्राणां पाठे त्वरितेन न भाव्यमपि तु धैर्यं प्रदर्शनीयं भवति लय समर्थमित्यस्य लय युक्तत्वमित्येते उत्तमपाठकस्य षड्गुणाः अभिव्यक्ताः नारदीय शिक्षानुसारं पाठगायन संदर्भे रक्त पूर्ण अलंकृत प्रसन्न व्यक्त विकृष्ट श्लक्ष्ण सम सुकुमार मधुर इत्याख्याः दशगुणाः प्रकीर्तिताः पाठदोषः पाणिनिशिक्षाकारः पाठकस्य भेदं निरूप्य तत्सम्बद्धान् कतिपयदोषान् अपि निगदति येषां परिहारः पाठसन्दर्भे नूनमेव कर्तव्यः येभ्यो दोषेभ्यो निर्दुष्टः पाठ एव समीचीनपाठ इत्यभिधातुं शक्यते तस्मात् पाठदोषं विज्ञायैव पाठकैः पाठः करणीयः पाठसम्बन्धिदोषाणां संख्या विविधग्रन्थेषु भिन्नभिन्नतया प्रतिपादिता अस्ति
तत्र पाणिनीय शिक्षानुसारम् 18 पाठदोषाः श्लोकद्वयेन प्रकीर्तिताः। तत्र प्रथमश्लोकेन 8 दोषाः, द्वितीयेन तु 10 दोषाः परिगणिताः वर्तन्ते। तथा च श्लोकौ शङ्कितं भीतमुद्घुष्टमव्यक्तमनुनासिकं काकस्वरं शिरसिगं तथा स्थानविवर्जितम् उपांशु दष्टं त्वरितं निरस्तं विलम्बितं गद्गदितं प्रगीतं निष्पीडितं ग्रस्तपदाक्षरं च वदेन्नदीनं न तु सानुनास्यम्। यद्यपि पाणिनीय शिक्षायां यद्दोषद्वयमुपात्तमस्ति तत् पंजिकासु नोपलभ्यते, तथापि नारदीय शिक्षायां, याज्ञवल्क्य शिक्षायां, ऋग्वेद भाष्य भूमिकायां ईषत् परिवर्तन पुरस्सरम् अथवा साक्षादनुकरण पूर्वकं तु उपलभ्यत एव। विविध कोशग्रन्थेष्वपि मे दोषाः विवेचिता वर्तन्ते। तद्यथामरकोशस्य आदिकाण्डस्य शब्दादिवर्गे निरस्तं त्वरितोदितमिति इत्यादि रीत्या दोषवन्ति उच्चारणानि बहुधा व्याख्यातानि अवलोक्यन्ते। किंच मेदिनीकोशेऽपि निरस्तस्त्रिषु निष्ठूयते प्रेषितेषौ द्रुतोदिते संत्यक्ते च प्रतिहिते इत्यादिना उच्चारणदोषः विचारितो वर्तते। आकृत्युपदेशात् सिद्धमिति चेत् संवृतादीनां प्रतिषेधः इति वार्तिकस्य व्याख्यानावसरे संवृत प्रभृति पाठदोषाणां परिगणनं महाभाष्यकारानुसारेण तत्र 12 संख्याकाः दोषाः प्रगणिताः। तथा चाविकलं भाष्यम् आकृत्युपदेशात् सिद्धमिति चेत् संवृतादीनां प्रतिषेधो वक्तव्यः। के पुनः संवृतादयः? संवृतः, कलः, द्मातः, एणीकृतः, अम्बूकृतः, अर्धकः, ग्रस्तः, निरस्तः, प्रगीतः, अपगीतः, क्षीणः, रोमश इति। तत्रैवाग्रे अपराः इति कुर्वता भाष्यकृता अन्येषां मतमवलम्ब्य 12 दोषाः प्रकारान्तरेणापि अभिहिताः। यद्यपि प्रायः इमे पूर्वोल्लिखिता एव, तथापि कतिपय दोषाः तद्भिन्नापि वर्तन्ते। तथा च श्लोकः ग्रस्तं निरस्तमवलम्बितं निरहतमम्बूकृतं ध्मात मथो विकम्पितं संदष्टमेणीकृतमर्धकं द्रुतं विकीर्णमेताः स्वरदोषभावनाः। नारदीय महापुराणानुसारं पाठदोषाणां संख्या 14 वर्तते। तथा च श्लोकः शङ्कितं भीषणं भीतमुद्घुष्टमनुनासिकं काकस्वरं मूर्धगतं तथा स्थानविवर्जितं विस्वरं विरसं चैव विश्लिष्टं विषमाहतं व्याकुलं तालहीनं च गीतिदोषाश्चतुर्दश। सम्प्रति उच्चारण संबंधी दोषाणां पाणिनीय शिक्षा महाभाष्य नारदीय महापुराणमिति ग्रंथत्रय परिपेक्ष्य एवेह परिगणनं क्रियते। शिक्षा शास्त्रनये पाठ वाक्य वर्ण पदगतादिभेदेन बहुविधाः हेयोच्चारण दोषाः व्याख्याता वर्तन्ते। किंच वर्णोच्चारण दोषाणामपि स्वर वर्णगत दोषः, व्यंजन वर्णगत दोषः, स्वर वर्णोभयगत दोषश्चेत्यवान्तर्भेदाः संभवन्ति। एतत् सर्वं कौण्डिन्यायन शिक्षायाः बलाध्याये वर्णोच्चारण दोष विवेकाधिकरणे, सामाध्याये हेयोच्चारण निरूपणे, पाठक दोष निरूपणे, पदोच्चारण दोष निरूपणे, वाक्योच्चारण दोष निरूपणे च प्रकामं विचारितम् आस्ते। पाणिनीय शिक्षायां तो शङ्कितमित्यादि पूर्वोक्त श्लोकेन सामान्य रूपेण वर्णोच्चारण दोषाः उपांशु दष्टम् इत्यनेन वाक्योच्चारण दोषाश्च वर्णिताः। तथापि मे सर्वे पाठदोषाः इति मंतुं शक्यते एव। इदानीं पाणिनीय शिक्षायां परिगणित दोषेषु प्रत्येक दोषमादाय तद्विषये किंचित् विचार्यते। शङ्कितः शङ्कया युक्तः संपृक्तो वा शङ्कित इत्युच्यते। ओकारौकारोच्चारण संदर्भे किमयम् ओकारः अथौकारो वा इति संदिहानः पाठकः शङ्किताख्य पाठदोषमाचरति। अस्यैव पाठदोषस्यापराभिधानम् एणीकृत इति। अयंच दोषः कंठरवेण भाष्यकृता पाठोच्चारण वेलायां परिगणितः। भीतिः उच्चारण समये अंतर्मुखमिव भयसहितोच्चार्यमाणो ध्वनिरेव भीतिदोष इत्युच्यते। अम्बूकृत नामकः दोषोऽपि भीतिदोषस्य पर्यायत्वेन मंतुं शक्यते। अतएव श्रीकैयटः महाभाष्यस्य प्रदीपव्याख्यायां
यो व्यक्तोप्यन्तर्मुख इव श्रूयते स अम्बूकृत इति व्याख्याति। उद्घुष्टः क्रोधरोषादिवशात् दन्तोपरि दन्ताघातेन प्रयुक्तमुच्चारणम् उद्घुष्टोच्चारण दोषो भवति। अत्र वर्णोच्चारणं पिष्टं क्षरणशीलं वा भवति। अव्यक्तः व्यक्तं स्पष्टं न व्यक्तमिति अव्यक्तम् अर्थात् अस्पष्टमिति भावः। अस्यायमर्थः यत् यादृशोच्चारणे वर्णानां स्पष्टाभिव्यञ्जकता न भवति तदेवोच्चारण दोषः अव्यक्ताख्यः। अनुनासिकः मुखनासिकावचनोनुनासिकः इति पाणिनीय सूत्र अनुशासनेन मुख नासिकयोच्चार्यमाण वर्णस्य अनुनासिक संज्ञा विधीयते। किंतु यदा वक्त्रा निरनुनासिक वर्णमपि अनुनासिकीकृत्य उच्चार्यते तदैव अनुनासिकाख्य पाठ दोषः प्रसज्यते। काकस्वरः काकस्वरैव कर्कशध्वनिना उच्चार्यमाणमुच्चारणं काकस्वर नामक पाठ दोषः मन्यते। यथा नृहि पाहि इत्यादिषु स्थलेषु विसर्गस्योच्चारणमेव अतिकर्कशमपि च कंठमतीव संपीड्य क्रियमाण कटुनादः काकस्वर नामक दोषो भवति। शिरसिगः शिरसिगः इत्यस्य मूर्धा पीडितकः इत्यर्थो भवति। यदा उच्चारयिता अतितारस्वरेण वर्णादीन् अपूर्णतयोच्चारयति तदा एवं भूतोच्चारणं शिरसिगः इत्याख्यः पाठदोषो विधीयते। अस्यैव पाठदोषस्यापरं नाम मूर्ध्निगत उत्तमाङ्गपीडितश्चेत्यादि वर्तते। स्थानविवर्जितः वर्णादीनां स्वस्थानविच्युतमुच्चारणमिति भावः। शिक्षाशास्त्रनये वर्णादीनाम् उच्चारणस्थानानि पूर्णतया सुनिश्चितानि वर्तन्ते। तद् विरुद्ध भिन्नस्थानात् भिन्नवर्णानाम् उच्चारणं स्थानविवर्जिताख्य उच्चारण दोषो भवति। उपांशुदष्टः इत्यस्य अन्तर्मुखजल्पितमित्यर्थः। दन्तपङ्क्तिविश्लेषरहित मनिर्गत शब्दोच्चारणमेवोपांशुदष्टः दोषो भवति। त्वरितः अत्यंत क्षिप्रमुच्चरितः वर्णः त्वरित दोषग्रस्तो भवति। यद्यपि अननुनासिकस्यापि सानुनासिकोच्चारणं त्वरितेनोच्चारणेन संभवितुमर्हति तथापि कथं तस्य पृथक् ग्रहणमित्यत्र एवं प्रकारेण समाहितुं शक्यते यद् अनुनासिक इति विषयः वर्णोच्चारण विषयकस्तत्रैव त्वरित इति वाक्योच्चारण विषयक दोषः। निरस्तः वर्णादीनां निष्ठुरतया भाषितमित्यर्थः। वर्णादीनाम् उच्चारणे सौष्ठव संपादन भावपूर्वकमुच्चारणं निरस्ताख्यो पाठदोषो भवति। निरस्तं त्वरितोदितम् अमरकोशकारोक्तरीत्या त्वरितेनोदितस्यैव निरस्तत्वम्। एतेन अत्रापि त्वरितापेक्षया पार्थक्येन ग्रहणादस्य अनौचित्यमुपयाति। तस्माद् निरस्तस्य कश्चित् भिन्नार्थ ऊहनीयः। तस्माद् निरस्तस्त्रिषु निष्ठूयते प्रेषितेषु द्रुतोदिते संत्यक्ते च प्रतिहिते इति मेदिनीकोशकारस्य वचनमङ्गीकृत्य निष्ठ्यूतार्थे निरस्तस्य व्यवहारः कृतः। अम्बूकृतं सनिष्ठीवम् इत्यमरकोशकारोक्तरीत्या अम्बूकृतरूपार्थः निरस्तस्य पर्यायत्वेनावगन्तुं शक्यते। विलम्बितः विलम्बेन उच्चारितमित्यर्थः। शिक्षाशास्त्रानुसारं वर्णादीनाम् उच्चारणादीनां नियतकालमात्रादिकं निर्धारितं वर्तते। तदतिरिच्य अतीव मन्दगत्योच्चारणं विलम्बिताख्यदोषो भवति। वर्णान्तरसन्निभः अविलम्बितः इत्याह कैयटः स्वकीय प्रदीप व्याख्यायां। गद्गदितः शिथिलकण्ठेन वर्णादीनाम् उच्चारणं गद्गदित पाठदोषो भवति। प्रगीतः प्रमत्तगानमिव प्रमत्तभावेन उच्चारणं प्रगीताख्यदोषः कथ्यते। अथवा सामवेदमन्त्राणामिव तद्भिन्नस्थलेष्वपि मन्त्रादीनां गानस्वरयुतमुच्चारणं प्रगीत इत्युच्यते। कैयटोप्याः प्रदीप व्याख्यायां प्रगीतः सामवदुच्चरितः। निष्पीडितः अत्यंत दार्ढ्येन स्थानकरण संयोगेन वर्णानाम् उच्चारणम् अथवा वर्णनिष्पीडन पूर्वकोच्चारणं निष्पीडिताख्यः दोषो भवति। ग्रस्तपदाक्षरः ग्रस्तानि निगृणीतानि पदाक्षराणि यत्र तत् ग्रस्तपदाक्षरमुच्चारणं भवति। अयं भावः यस्मिन् उच्चारणे पदाक्षराणां निग्रहणं कृत्वा उच्चारणं विभाव्यते
तदेवायं ग्रस्तपदाक्षरनामक दोषो भवति। एकेन पदेनान्यस्य पदस्य एकेन अक्षरेण अन्यस्याक्षरस्य अतिक्रमणेन आच्छादनेन वा क्रियमाणमुच्चारणमेवायं दोषः। वर्णरहितः मूलश्लोके वदेन्न दीनमित्यस्यैवार्थः वर्णरहितः। अस्यायं भावः यद् वर्णोच्चारणोत्साहहीनत्वं यादृशोच्चारणे अवाप्यते तादृशस्यैव वर्णरहितत्वमिति भावः। सानुनास्यः सर्वत्र आनुनासिक्य विशिष्ट पाठो यदि भवति चेत् तस्य सानुनास्यत्वम् अर्थात् सारस्त्वयमेव यत् निरनुनासिकोऽपि वर्णः सानुनासिकतया न पठनीयः। इह कतिपयदोषाणां शब्दान्तरेण पुनरुक्तिस्तु दोषनिषेधप्रयुक्त दार्ढ्यायैव अभ्युपगन्तव्या। इदानीं महाभाष्ये ये संवृतादयः 12 दोषाः अभिहिताः तद्विषये विचार्यते किञ्चित्। तत्र आकारादीनां संवृतत्वं दोषावहमिति प्रसिद्धमेव। कलस्तु स्थानान्तरनिष्पन्नः काकलित्वेन प्रसिद्धः ध्वनिविशेष एव। अयं भावः निर्धारितस्थानातिरिक्तस्थानात् जायमानत्वे सति काकलिध्वनिसाम्यत्वं कलत्वमिति भावः। यस्मिन्नुच्चारणे श्वासभूयिष्ठतया ह्रस्वोऽपि दीर्घवत् श्रूयते तादृशोच्चारणमेव उद्मात इति एणीकृतः। यथा अवशिष्टः किमयमोकारः आहोस्वित् औकारः इति संदेहः। यथा अविशिष्टः किमयमोकारः औकारः इति संदेहः। यत्र प्रसरति तत्रैव एणीकृतत्वमिति भावः। यः व्यक्तोऽपि अन्तर्मुखमिव श्रूयते स अम्बुकृतनामकः दोषो भवति। यत्रोच्चारणे दीर्घोऽपि वर्णः ह्रस्वत्वो कालसङ्कोचेनोच्चारितत्वात् ह्रस्व इव लक्ष्यते तादृशमेवोच्चारणमर्धकाख्यदोषो भवति। जिह्वामूले निगृहीतत्वाद् अस्पष्टोच्चारणमेवाव्यक्तत्वमिति भावः। भावनादिशून्येन सन् निष्ठुरतयोच्चारणं निरस्त इति साममन्त्रवद् गायनशीलक्रिययोच्चारणं प्रगीताख्योच्चारणदोषः मन्तव्यः। समीपस्थस्य वर्णान्तरस्य गीत्या अनुरक्तत्वं यत्रोच्चारणे भवति तस्योपगीतत्वं मन्तव्यं। कंपमानः उच्चारणदोषः क्षीणेत्यभिधीयते। अतीव गभीरेण विभाव्यमानमुच्चारणं रोमशीत्युच्यते। संवृतादीनाम् अतिरिक्तत्वेनापि अपराः इत्यादिना 12 संख्याकानां पाठदोषाणां यस्तावत् संग्रहः भाष्यकृताकारि तत्र कतिपयदोषाः प्रदीपावलोके विचार्यते। संवृतादीनाम् अतिरिक्तत्वेनापि अपराः इत्यादिना 12 संख्याकानां पाठदोषाणां यस्तावत् संग्रहः भाष्यकृताकारि तत्र कतिपयदोषाः प्रदीपावलोके विचार्यन्ते। तद्यथा वर्णान्तरसन्निभः अवलम्बिताख्य उच्चारणदोषो भवति। अतीव रूक्षरूपेण क्रियमाणोच्चारणदोषः निरहत इत्यभिधीयते। वर्धितमिव यदुच्चारणं भवति तत्सन्दष्टः इति कथ्यते। वर्णान्तरे प्रसृतः यः दोषः स विकीर्ण इति कथ्यते। इदानीं कालक्रमानुसारेण वेदपाठपरिपाटी वर्ण्यते। कालक्रमानुसारेणापि वैदिकमन्त्राणां पाठविधानस्य परम्परा वर्तते। तदेव विनिर्दिशति पाणिनीयशिक्षाकारः श्लोकेनानेन। तथा च श्लोकः प्रातः पठेन्नित्यमुरस्थितेन स्वरेण शार्दूलऋतोपमेन माध्यन्दिने कण्ठगतेन चैव चक्राह्वसङ्कुचितसन्निभेन। अयं भावः ब्राह्ममुहूर्ते विधीयमान संध्या वन्दनाग्निहोत्र प्रभृति नित्यकर्मसु मन्त्रादीनाम् उच्चारणं सिंहगर्जनमिव हृदयप्रदेश सन्निहितस्वरेण कर्तव्यम्। मध्याह्नवेलायां तु यागादिकर्मसु चक्रवाकस्वरैव विशदेन स्वरेण मंत्रोच्चारणं विभावनीयम्। एतेनेदं फलति यत् ध्वनीनामुच्चारणे उच्चारणस्थानानां महत्वपूर्णस्थानं वर्तते। किंच विविधोच्चारणस्थानेभ्यः जायमानमुच्चारणं कालभेदेनापि प्रभावितं भूत्वा भिन्नमेव प्रभावं जनयति। अतएव ब्राह्मवेलायामुच्चारणं शार्दूलध्वनिरिव गम्भीरं भवति। तदा वेदमन्त्रादीनामुच्चारणं सिंहनादसदृशेन अतिगम्भीरेण हृदयसंस्थितस्वरेण क्रियते।
प्रातःकालीनोऽयं स्वरः मन्त्रोच्चारणस्य स्वरात्मिकाभिव्यञ्जनां विशिष्टमहत्त्वञ्च प्रख्यापयति। मध्याह्नसमये कण्ठविवरस्य वैषद्येन चक्रवाककूजितस्वरेण इव स्वरेण मन्त्रोच्चारणं विधेयमिति भावः, येन मन्त्रोच्चारणे सम्मोहः माधुर्यं च आयाति। इत्थं प्रातः मध्याह्ने च मन्त्रादीनां कथमुच्चारणं कर्तव्यमिति प्रतिपाद्य सम्प्रति सायंकालीनोच्चारणं कथं विधेयमिति निरूपयितुमुपक्रमते शिक्षाकारः तारमित्यादिना। तथा च श्लोकः तारं तु विद्यात्सवनं तृतीयं शिरोगतं तच्च सदा प्रयोज्यं मयूरहंसान्यभृतस्वराणां तुल्येन नादेन शिरस्थितेन। अत्र श्लोके तारमित्यस्य उच्चतरमित्यर्थः। तत्रैव सवनशब्दः सायंकालार्थपरः, येन तृतीयं सवनमित्यस्याभिप्रायः सायंकालीनसन्ध्यावन्दन यज्ञकर्मादिकं बोध्यम्। अतः सायंकालीनवेलायां सन्ध्यावन्दनप्रभृत्यनुष्ठानेषु मयूरहंसकोकिलस्वराणामिव मूर्धगतोच्चार्यमाणस्वरेण मन्त्रादीनां पाठः करणीय इति विशेषरूपेणावधेयं भवति। अस्मिन् समये उच्चार्यमाणस्वरस्य प्रसरणशीलत्वात् दूरदेशपर्यन्तमपि मधुरमन्त्रोच्चारणध्वनिः श्रूयते। अत्र केषाञ्चन मतानुसारं प्रातःकालादिसामान्यकाल एव स्वरविशेषप्रयोगस्य विधानमेव साधयति पूर्वोक्तश्लोकद्वयम्। किन्तु अत्र वैदिकसोमयागस्य प्रातःसवनादिषु उच्चार्यमाणशास्त्रादिवाक्यानाम् उच्चारणे प्रयोज्य विशेषविधानार्थमेव सवनशब्दस्य प्रयोगः। अयमेवार्थः ऐतरेयब्राह्मणे एवमभिव्यक्तीकृतः। तद्यथा यदा वा एष प्रातरुदेत्यथ मन्द्रं तपति तस्मान् मन्द्रया वाचा प्रातःसवने शंसेत। अथ यदा अभितरामेत्यथ बलिष्ठतमं तपति तस्मात् बलिष्ठतमया वाचा तृतीयसवने शंसेत। इत्थं प्रातःकाले मध्याह्नकाले सायंकाले च मन्त्रादीनाम् उच्चारणे पाठकस्य कृते शिक्षानुगुणं नितान्तमपेक्षित स्वरज्ञानं पशुपक्षिविशेषनादस्वरसादृश्यपूर्वकमिह प्रबोधितं पाणिनीय शिक्षाकृता श्लोकद्वयेन। स्वरवर्णकृत दुष्टपाठस्य फलमिदानीं विचार्यते। वेदार्थज्ञाने स्वरज्ञानं सर्वथा प्रसिद्धमेव। स्वरहीनमन्त्राणां पाठः न तावद् यथार्थमभिव्यनक्ति अपि त्वनिष्ठार्थमेव जनयति। तस्मात् स्वरतो वर्णतो वा हीनः यः मन्त्रपाठो भवति स खलु न केवलं ऋत्विजः अपि तु यजमानस्यापि घातको भवति। न च मन्त्रपाठस्य ऋत्विजः कर्मत्वात् कथं स्वरवर्णविहीनपाठेन यजमानस्य हानिरिति वाच्यम्। यतो हि ऋत्विगादिकृतहोमाद् यजमाने धर्मोत्पत्तिरिव तत्कृतापशब्दप्रयोगाद् यजमाने प्रत्यवायोत्पत्तिरिति स्वीकारादिभावः। अतः उदात्तादिस्वरधर्मसंस्कार सहित एव मन्त्रपाठो विधेयः, अन्यथा तु प्रत्यवाय एव। तथा च श्लोकः मन्त्रो हीनः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुः स्वरतोपराधात्। अस्य सरलार्थस्त्वयमेव यत् स्वरतो वर्णतो वा रहितः वैदिकमन्त्रः मिथ्या प्रयुक्तः सन् अभीष्टार्थं न साधयति। यथा अन्तोदात्तत्वापराधप्रयुक्तदुष्टशब्दस्य इन्द्रशत्रुः इत्यस्य प्रयोगः वाग्वज्रो भूत्वा यजमानं वृत्रासुरं जघान इति। स्वरवर्णदोषयुक्तत्वं हि वेदमन्त्राणां मिथ्यात्वमिति भावः। अतएव वर्णरत्नप्रदीपिकायामपि उक्तं यत् स्वरवर्णहीनपाठो अशुभसूचको निष्फलश्च भवति। तथा च श्लोकः मन्त्रो यः स्वरतो हीनो वर्णतो वापि कुत्रचित् निष्फलं तं विजानीयात् तथैवाशुभसूचकम्। किञ्च तत्रैव दार्ढ्येनेदमपि प्रतिपादितं यत् वेदमन्त्राणां प्रयोगाय स्वरवर्णाक्षरमात्रादीनां ज्ञानं परमावश्यकमिति। तद्यथा स्वरो वर्णोऽक्षरं मात्रा तत्प्रयोगार्थ एव च मन्त्रं जिज्ञासमानेन वेदितव्यं पदे पदे। तस्माद् वैदिकमन्त्रादीनां सस्वरं साधूच्चारणं कर्तव्यं। तस्मात् मन्त्रपाठे अतीव सावधानेन भाव्यम्, अन्यथा एतत् सर्वमनिष्टकर्मेव भवति। वर्णस्वरदोषं प्रदर्शयन्
शिक्षाकारः स्वरवर्णकृतदुष्टोच्चारणस्य फलमपि निरूपयति। अवक्षरमनायुष्यं विस्वरं व्याधिपीडितम् अक्षताशस्त्ररूपेण वज्रं पतति मस्तके। अयं भावः दुष्टाक्षरम् आयुर्नाशकं भवति, स्थानवर्जितं चाक्षरं व्याधिपीडकं च भवति। किंच स्वरवर्जितोच्चारणं वाग्वज्रं भूत्वा यजमानस्य शिरसि निपत्य तस्य प्राणान् हरति इति भावः। दोषवदुच्चारणे हानेः प्रदर्शनं याज्ञवल्क्यशिक्षाकारेणैव मकारि। उपांशु त्वरितं चैव योधीते वित्रसन्नपि अपरूपशास्त्राणां संदेहे स प्रवर्तते। स्वरवर्णकृत दुष्टपाठ प्रत्यवाय परिहाराय वेदमन्त्रादीनां शिक्षाशास्त्रानुगुणं स्वरवर्णाद्यनुगुणं समीचीनमुच्चारणं विधेयम्। इदानीं सम्यक् पाठकरणस्य फलं निरूप्यते। पाणिनीयशिक्षाकृता समीचीनपाठस्य फलं बहुधा प्रत्यपादि। तत्रादौ उच्चारणविधिप्रसङ्गे वर्णप्रयोगस्य ऐह्यलौकिक पारलौकिकोभयनिष्ठं महत्वास्पदं फलं प्रतिपादितम्। उक्तञ्च तेन सम्यग् वर्णप्रयोगेण ब्रह्मलोके महीयते। पुनः स्वरस्य माहात्म्यं हृदि निधाय समीचीनस्वरप्रयोगस्यापि महत्त्वम् एवं प्रकारेण प्रत्यपादि। तद्यथा सुस्वरेण सुवक्त्रेण प्रयुक्तं ब्रह्म राजते। एतावता शिक्षाकारेण उभयथा सम्यग् वर्णस्वरोच्चारणस्य विशिष्टफलं प्रतिपाद्य तदुपरि बलं प्रदत्तमस्ति। अस्मिन् पाठे भवद्भिः वर्णानां कियती संख्या पाणिनीयशिक्षानुसारं वर्तते इति अधिगतं। तत्र इदमधिगतं यत् 63 चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः। तत्रापि स्वराः कियन्तः अथ च स्पर्शवर्णाः कियन्तः अन्ये च ये वर्णाः सन्ति विसर्गः अनुस्वारः इत्यादयः वर्णाः तेषां संख्या कियती वर्तते, कथं च समाहत्य 63 चतुष्षष्टिर्वा वर्णाः भवन्ति इति विषयमाश्रित्य भवद्भिः सम्यग् अधिगतम्। अथ च तेषां वर्णानाम् उच्चारणस्थानं किं किं भवति। यथा कथञ्चित् कश्चित् वर्णः कंठस्थानेनोच्चार्यते, कश्चिच्च वर्णः उरःस्थानिकः भवति, कश्चिच्च वर्णः तालव्यस्थानिकः भवति। इत्येवं सर्वेषां वर्णानां किं किं स्थानं कश्च तेषां वर्णानां प्रयत्नः इति विषयमाश्रित्य भवद्भिः सम्यग् अधिगतम्। तर्हि उच्चारणप्रयत्नविवेकः कथं करणीयः, कथं च वर्णस्योच्चारणं सम्यक् करणीयं। यतो हि दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह। स वाग्वज्रो यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधादित्यादि विवृतं वर्तते। तदनुसारं वर्णस्य सम्यक् उच्चारणं कर्तव्यम्। अथ च वर्णस्य उच्चारणकाले कीदृशी प्रक्रिया स्वीक्रियते जनेन इत्यपि अत्र वैज्ञानिकं यः विमर्शस्य विषयः भवति, वैज्ञानिको विमर्शस्य यः विषयो भवति, तदनुसारं कथं वर्णाः उच्चार्यन्ते, का च प्रक्रिया मनसि भवति इत्यादि सर्वम् अस्य पाठस्य माध्यमेन भवद्भिरधिगम्यते।